हरिः ओम् श्रीमन्नारायणीयमु अरवति आरो दशकमु रासक्रीड उपयातानां सुदृशां कुसुमायुधबाणपातविवसानाम् अभिवाञ्छितं विधातुं कृतमतिरपि ताजगाथ वाममिव गगनगतं मुनिवहं श्रावयितुं जगिथ धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी मेणीदृशः परं दीनाः मामा करुणा सिन्धो परित्यजेत्यतिचिरं विले पुस्ताः तासां हृदितैर्लपितैः करुणाकुलमानसो मुरारे त्वम् ताभिः समं प्रवृत्तो यमुना पुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत् सुन्दरयमुना तटान्तवीथीषु गोपीजनोत्तरीयैरापादित संस्तरोऽन्यशीदस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैस्त्वमङ्गनालोकमाकुली चकृषे वासोहरणदिने यद् वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवस स्वान्तानां कान्तसुभ्रुवामदधाः कन्दलितघर्मलेशम् न्दमृदु स्मेरवक्त्रपाथोजं नन्दसुत त्वां त्रिजगत् सुन्दरमुपगूह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमेहि त्वं नितरामङ्गारमयस्तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गपयोधर సాధు ఆరాధయే భవంతం పవన పురాధీశ శమయ సకల గదా రాసక్రీడాను అరవది ఆరో దశకం సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద గోవిందలక్ష్మీనారాయణ నారాయణ గోవింద अरवति एडो दशकमु स्फुरत् परानन्द स्फुरत्परानन्दरसात्मकेन त्वया समासादित भोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्ष्यः मिलीयते सौमयि मय्य मायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्द भूः राधाभिधां तावदजातगर्वामतिप्रियां गोपवधू मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते ध जाततापाः समं समेताः कमलाय ताक्ष्यः वने वने त्वां परिमार्गयन्त्यो विषादमापुर्भगवन्नपारं हाचूतः चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोर इत्यादितास्त्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरोममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः चे किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया वियुक्तां ददृशुश्च राधाम् ततः समं ता विपिने समं तात् तमोऽवतारावधि मार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते भृसं विलेपुश्च जगुर्गुणांस्ते तथा व्यथा संकुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासि సందిగ్ధ సందర్శనమాత్మకాంతం ీక్షన్య సహసా తం కిం న చక్రు ప్రమదాత్వం గదాత్ పాళయ మారుస శ్రీకృష్ణ అంతర్ధానము గోపికులు శ్రీకృష్ణునికే వెతుకుతాను అరవది ఏడవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದಗವತ್ ಸಾಕ್ಷಾತ್ಕಾರ ವಿಲೋಕನಾ ಕೃಷ್ಣ ಗೋಪಿ ಕಾ ಜನಾಕುಲ ಕೃಷ್ಣ ಪಂಕಜೇಕ್ಷಣ ಅಮೃತಧಾರು ಇವ ಸ್ಥಿ ದ तदनु काचन कृष्णा सपदि गृह्णति कृष्णा निर्विशङ्कितं घनपयोधरे कृष्ण संनिधाय सा पुलकसंवृता कृष्णा तस्थुषी चिरम् तव विभो परा कृष्णा कोमलं भुजं निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णाप्राणमारुतं प्रतिनिरुन्धती कृष्णा वाति हर्षुला अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितं प्रतिगृहय तत् कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामतां विकरुणो वने कृष्णा संविहाय मामपगतो सिख कृष्णा त्वामिह स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदाकुलैः कृष्णवल्लवीजनैः सममुपागतो मुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने खुश्रुनभासुरे कृष्ण पर्यशोभथाः कतिविधा कृपा कृष्णा केऽपि सर्वतो धृतदयोदया कृष्णा केचिदाश्रिते कतिचिदीदृशा कृष्ण मादृशेष्वपीत्यभिहितो कृष्ण भवान् वल्लवी जनैः अयि कुमारिका कृष्णा नैव शिङ्क्यतां कठिनता कृष्णा मयि प्रेम कातरे मयितु चेतसो कृष्ण वोनुवृत्तये कृतमिदं मयेत् कृष्णावोचिवान् भवान् अयि निसंयतां रधे जीववल्लभा प्रियतमो जनो कृष्णा नेदृशो मम तदिह रम्यतां कृष्ण रम्ययामिनीष्वनुपरोधमित् कृष्णालपो विभो इति गिराधिकं कृष्ण मोदमे दुरैर्व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुको कृष्ण रासखेलने गुरुपुरीपते कृष्ण पाहि मां ददात् गुरुपुरीपते कृष्ण पाहि मां ददात् गुरुपुरी कृष्ण पाहि मां ददात्

ृत काञ्चि काञ्चितमुदं च दं नूपुरं रासकेलिपरिभूषितं तव हि रूपमी कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले परिमण्डले अन्तरासकलसुन्दरीयुगलमिन्दिरारमण संचरन् मञ्जुलां तदनुरासकेळिमयि कञ्जनाभसमुपादधाः वासुदेव तव भासमानमिह रासकेलिरससौरभं दूरतोऽपि खलु नारदा गदितमाकलय्य कुतुकाकुला पेषभूषणविलास पेसलविलासिनीशतसमावृता नाकतो युगपदागता वियतिवेगतोऽथ सुरमण्डली वेणुनादकृत तानदानकलगानरागगतियोजना लोभनीय मृदु कृत पाणिसङ्क्वणितकङ्कणं च मुहुरं सलम्बितकराम्बुजं श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरं श्रद्धया विरचितानुगानकृततारतार मधुरस्वरे मणिभूषणे सन्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदां कुलं चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलं स्निन्हसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव काचिदाचलितकुन्तला नवपटीरसार घनसौरभं वञ्चनेन तव सञ्चुचुम्ब भुज मञ्चितोरुपुलकाङ्कुरा कापि गण्ड सन्निधाय निज पुण्यपूरनिधिरन्ववाप तव पूगचर्वित रसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्यदधुरङ्गनाः किमुन गानमी गानमीसविरतं क्रमेण किल वाद्यमेलनमुपारतं ब्रह्म सदसि केवलं ननृतुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केळिसंवृदित निर्मलाङ्गन निर्मलाङ्ग स सुभगात्मनां मन्मथा सह न चेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिरा दधित्थ मारवीर परमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः पयसि चारु नाम विहृतिं यथाः काननेऽपि च विसारि शीतलकिशोर मारुतमनोहरे सूनसौरभमये विलेसिथ विलासिनीशत विमोहनं कामिनीरिति हि यामिनीशु खलु कामनीयकनिधे भवान् पूर्णसम्मदरसार्णवं कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह ಪಶುಪಾಂಗ ಬಹುಮಾನಯನ್ ಭಕ್ತ ಲೋಕ ಗಮನೀಯ ರೂಪ ಕಮನೀಯ ಕೃಷ್ಣ ಪರಿಪಾಹಿ ಮಾಂ ರಾಸಕೇಳಿಯನು ಅರವತ್ತು ತೊಂಬದ ದಶಕಮ ಸಮಾಪ್ತಮು ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ

व्रजपमुग्रनागस्तदा समुन्मुखमधोल्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहिति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरीम् सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसं तैः मां व्यधुर्वाहसं भवत्पदसमर्पणादमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययौ व्रजपदं च गोपामुदा कदापि खलु सीरिना विहरति त्वयि स्त्रीजनैः जहार धनदानुगस् सखिल शिङ्खचूडो बलाः अतिद्रुतमनुद्रुतस्तमथ मुक्त नारीजनम् रुरोजिथ शिरोमणिं हलभृते च तस्या ददाः दिनेषु च सुहृज्जनैः सह वनेषु लीलापरम् भवन्तमरीदृशाममृतपारणादायिनं विचिन्त्य किमुनालपन् विरहिता पिता गोपिकाः भोजराज भृतकस्त्वथ कश्चित् कष्टदुष्टपथ निष्ठुराकृतिरपष्ठु निनादस्तिष्ठते स्म भवते वृषरूपी शाक्वरोथ जगति धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमासु परिघूर्ण्यपशूनां छन्दसां निधिमवाप भवन्तं तुङ्गशृङ्गमुखमास्वभियन्तं सङ्गृहय्यरभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मा मर्दयन्न मदयः सुरलोकम् चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्धते च वृषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामय मिहोक्षविभेदी इद्धमात्तहसितैः सह गोपैर्गेहगस्त्वमव वातपुरे सा సుదర్శనుడు అను గంధర్వునుకు శాప విముక్తి శంఖచూడ వృషభాసురుల సంహారము అను డెబ్బదివ దశకం సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద హరి ఓం